श्रीशिवमहिम्नः स्तोत्रम्। महिम्नः पारन्ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। अथावाच्यः सर्वस्वमतिपरिणामावधिगृह्णन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः। अतीतः पन्थानन्तव च महिमा वाङ्मनसयो रतद्व्यावृत्यायञ्चकितमभिधत्ते श्रुतिरपि। स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः। मधुस्फीता वाचः परमममृतन्निर्मितवत तव ब्रह्मन् किं वागपि सुरगुरुर्विस्मयपदम्। मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता। तवैश्वर्यं यत्तज्जगदुदयरक्षाप्रलयकृत् त्रयी वस्तुव्यस्तं तिसृषु गुणभिन्नासु तनुषु। अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः। किमिहः किङ्कायः स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च। अतर्क्यैश्वर्ये त्वय्यनवसरदुःस्थो हतधियः कुतर्कोऽयं कांश्चिन्मुखरयति मोहाय जगतः। अजन्मानो लोकाः किमवयववन्तोऽपि जगता मधिष्ठातारं किं भवविधिरनादृत्य भवति। अनीशो वा कुर्याद्भुवनजननेकः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे। त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च। रुचीनां वैचित्र्याद्रिजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव। महोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालञ्चेति यत्तव वरदतन्त्रोपकरणं। सुरास्तान्तामृद्धिं दधति तु भवद्भ्रूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो ध्रव्याध्रव्ये जगति गदति व्यस्तविषये। समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवञ्चिह्रे मित्वान्न खलु ननु धृष्टा मुखरता। तवैश्वर्यं यत्नाद्यदुपरि विरिञ्चिर्हरिरथः परिच्छेतुं यातावनलमनलस्कन्धवपुषः। ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयन्तस्थेताभ्यां तव किमनुवृत्तिर्न फलति। अयत्नादापाद्यत्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहूनभृतरणकण्डूपरवशान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहवलेः स्थिरायास्त्वद्भक्तेस्त्रिपुरहरविस्फूर्चितमिदम् अमुष्यत्वत्सेवासमधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि
प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्राम्णो वरद परमोच्चैरपि सति मधश्चक्रे बाणः परिजनविधेयत्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरित्वच्चरणयोर्न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविषं संहृतवतः सकल्माषः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः स पश्यन्निषत्वामितरसुरसाधारणमभूत् स्मर स्मर्तव्यात्मा न हि शिशुपत्यः परिभवः महीपादाघाताद् व्रजति सहसा संशयपदं पदं विष्णुर्भ्राम्यद्भुजपरिघरुग्णग्रहगणं मुहुर्द्यौर्दस्थ्यं यात्यनिभृतजटाताडिततटा जगद्रक्षायै त्वन्नटसि ननु वामैव विभूता वियद्व्यापीतारागणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्यः पृषतलुघुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयन्तेन कृतमि त्यनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रथाक्षोणीयन्ता शतधृतिरकेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिश्शर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिर्विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रबुधिया हरिस्ते साहस्रं कमलबलिमाधाय पदयोर्यदेको नेतस्मिन्निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहरजागर्ति जगतां क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवं श्रुतौ श्रद्धां वध्वा दृढपरिकरः कर्मसु जनः क्रिया दक्षो दक्षः क्रतुपतिरधीशस्तनुभृता मृषीणामार्त्विज्यं शरणदसदस्यात्सुरगणाः क्रतुभ्रेषस्त्वत्तः क्रतुफलविधानव्यसनिनो ध्रुवं कर्तुश्रद्धा विधुरमभिचाराय हि मखाः प्रजानाथन्नाथ प्रसभमभिकं स्वां दुहितरं गतं रोहिद्भूताम्रिरमयुषु मृष्यस्य वपुषा धनुष्पाणिर्यातं दिवमपि सपत्राकृतममं त्रसन्तन्तीत्यापि त्यजति न मृगव्याधरभसः स्वलावण्यशंसाधृतधनुषमह्नाय तृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवीयमनिरतदेहार्थघटना दवैति त्वामद्धावत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाचाः सहचरा श्चिता भस्मालेपस्रगपि नृकरोटे परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलमसि
मनः प्रत्यक्चित्ते सविधमवधायात्तमरुतः प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदा लोक्याह्लादं हृद इव निमज्यामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्तत्किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योमत्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रति गिरं न विद्मस्तत्तत्त्वं वयमिह तु यत्त्वन्न भवसि त्रयीन्तिस्रो वृत्तिस्त्रिभुवनमथोत्रीनपि सुरा नकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तिर्न विकृति तुरीयन्ते धामध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तं त्वां शरणदगृणात्योमिति पदम् भवः शर्वो रुद्रः पशुपतिरथोग्रः सह महां तथा भीमेशानाविति यदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रिया यास्मै धाम्ने प्रविहितनमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो नमः क्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदितमिति शर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणतिचेतः क्लेशवश्यं क्वचेदं क्व च तव गुणसीमोल्लङ्घिनी शश्वदृद्धिः इति चकितममन्दीकृत्य मां भक्तिराधा वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखालेखनी पत्रमुर्वे लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारन्न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलेर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानः रुचिरमलघुवृत्तैस्तोत्रमेतच्चकार अहरहर नवत्यन्धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवो महिम्नो नापरास्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम् दीक्षादानन्तपस्तीर्थं ज्ञानं यागादिकाः क्रियाः महिम्नस्तव पाठस्य कलान्नार्हन्ति षोडशीम् कुसुमदशननामा सर्वगन्धर्वराजः शिशुशशिधरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षीद्दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैस्तूयमानः स्तवनमिदममोघं पुष्पदन्तप्रणीतम् असमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम्
अनौपम्यं मनोहारि शिवमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमत्शङ्करपादयोः अर्पिता तेन देवेशः प्रीयतां मे सदाशिवः। तव तत्त्वन्न जानामि कीदृशोऽसि महेश्वर, यादृशोऽसि महादेव तादृशाय नमो नमः। एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते। श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः। एतत् श्रीपुष्पदन्तविरचितं श्रीशिवमहिम्नस्तोत्रम् श्रीसाम्ब सदाशिवार्पणमस्तु।